विषयाः भविष्यति। अन्यासु भाषासु पाणिनीयस्य कारकविभक्तिसिद्धान्तस्य अनुप्रयोगः रूस् भाषयाः उदाहरणाधारेण, यतोहि इति तु मम मातृभाषा अस्ति। सर्वैः प्रायः ज्ञायते यत् विश्वस्य इतिहासे सर्वासां भाषाणां व्याकरणेषु पाणिनिः व्याकरणमेव अत्यन्तं वैज्ञानिकं भवति। तेन समम् अन्यद् व्याकरणं नास्ति एव। पाश्चात्यः आचार्य हरिग् ब्रिग्स् महोदयः अभिप्रैति यत् पाणिनीय व्याकरणस्य पद्धतिः कृत्रिमा प्रज्ञा अर्थात् आर्टिफिशियल् इंटेलिजेंस इत्यस्याः पद्धतेः सादृश्यं भवति। अतः पाणिनीय व्याकरणं निमित्तीकृत्य अन्यस्याः भाषयाः व्याकरणस्य भिन्न भिन्न विषयाः वर्णयितुं शक्येयुः। यथा उदाहरणार्थं कारकविभक्ति प्रभेदस्य केस् कैटेगरी इत्यस्य विश्लेषणम् एनालिसिस् यत् पाणिनीय प्रस्तुतम्। अस्य विश्लेषणस्य अनुप्रयोगः प्रायः सर्वासां भाषाणां कृते भवेत् याः व्याकरणदृष्ट्या संस्कृतस्य तुल्याः सन्ति, अर्थात् यत्र विभक्तयाः एव भवन्ति, भिन्नासु विभक्तिषु पदानां रूपपरिवर्तनं प्रचलति। तद्यथा आङ्ग्लभाषायाम् अयम् अनुप्रयोगः न दृश्यते एव, यतोहि तस्यां रूपपरिवर्तनं सामान्यरूपेण न प्रवर्तते। विभिन्नाः अर्थाः प्रेपोजिशन्स् इत्येतैः उक्ताः ऑन, इन, एट, फ्रॉम, आउट इत्यादयः, परन्तु मुख्यशब्दस्य रूपं न परिवर्तते। फ्रॉम द टेबल, ऑन द टेबल, एट द टेबल, टेबल इत्येव रूपं भवति, परिवर्तनं न भवति। आदौ किञ्चित् वक्तव्यं किमर्थं रूस् भाषा एव उदाहरणरूपेण स्वीकृता आसीत्। भाषाविज्ञानदृष्ट्या रूस् भाषायाः संस्कृतस्य च अधिकं साम्यं दृश्यते। उभे भाषे एकस्मिन् भाषापरिवारे स्तः भारत यूरोपियनं भाषापरिवारे व्याकरणदृष्ट्या उभे भाषे फ्यूजनल फ्लेक्टिव भवतः, अर्थात् संस्कृत व्याकरणे एकेन सुबादिप्रत्ययस्य संयोजनेन एकत्वादिसंख्याः कर्त्राद्यर्थाः बुध्यन्ते। तथैव रूस् भाषायां शब्दस्य अन्तिमभागेन, शब्दस्य अन्तिमभागः इति तु वर्ड एंडिंग फ्लेक्शन इत्यनेन अनेके अर्थाः युगपत् निरूपिताः। उभयोः भाषयोः एकस्यैव शब्दस्य भिन्नानि विभक्तिरूपाणि भवितुमर्हन्ति, अर्थात् रूपपरिवर्तनं प्रवर्तते। अपि च भिन्न भिन्न विभक्तिभिः भिन्नाः अर्थाः प्रदर्शिताः व्याकरणदृष्ट्या। वक्तुं शक्यते यत् तयोः भाषयोः विस्तृता पदरचना विज्ञानस्य पद्धतिः, आङ्ग्लभाषायां डेवलप्ड मॉर्फोलॉजिकल सिस्टम उभयोः भाषयोः। विशिष्टमपि अस्ति यत् संस्कृतस्य रूस् भाषयाश्च विभक्तीनां संख्या अधिकं न भिद्यते। रूस् भाषायां 6 विभक्तयः सन्ति, संस्कृते तु 7। बहुवारम् इत्युक्ते वेरी ऑफन तेषाम् अर्थाः अपि सामान्याः सन्ति, इत्युक्ते अर्थदृष्ट्या सामान्याः विभक्तयाः समानार्थेषु प्रयुक्ताः। इदं प्रायः केवलं परिचयात्मकं भवति, तद्वारा द्रष्टुं शक्यते कुत्र उभयोः भाषयोः अस्मिन् विषये कारकविभक्तिविषये साम्यं, कुत्र अन्तरं वर्तते, कथां पाणिनीयस्य कारकविभक्तिसिद्धान्तः अन्यस्यां भाषायाम् उपयुक्तः भवितुमर्हति। रूस् भाषायाः विभक्तीनां संक्षिप्तविवरणं मयापि प्रदीयते विषयस्य अवगमनार्थम्। सर्वप्रथमम् उल्लेखनीयं यत् रूस् भाषाविज्ञाने यथा पाश्चात्यभाषाविज्ञाने सामान्येन कारककल्पना प्रसिद्धा नास्ति, अर्थात् कारकविभक्त्योः भेदः न दृश्यते। केस् इत्येव अस्ति, केस् आङ्ग्लभाषायाम्। अस्मिन् पारिभाषिकशब्दे कारकस्य विभक्त्याश्च वैशिष्ट्यानि युगपत् प्रदर्शितानि, अतः कदाचित् महती अव्यवस्था भवितुमर्हति यदि केस् इत्यस्य विषये काचन चर्चा क्रियते इति तु मम वैयक्तिकं मतम्। It means it's my personal opinion. Why it is so? कैश्चित् विद्वाद्भिः डीप केसेस् सिमेंटिक रोल्स निरूपिताः, ये संस्कृतस्य कारकानां किञ्चित् प्रकारेण तुलाः भवन्ति, अपि च रेग्युलर केसेस् इत्येतेभ्यः भिन्नाः सन्ति। अद्यैव उक्तं यस्यां प्रस्तुतौ स्मरति सिमेंटिक रोल्स, एतदेव सिमेंटिक रोल्स, डीप केसेस्। तथापि तादृशाः सिद्धान्ताः प्रसिद्धाः अतीव प्रसिद्धाः न सन्ति। सामान्य पाठ्यपुस्तकेषु, इन टेक्स्ट बुक्स, इन स्कूल्स एतत् सर्वं न पठ्यते। रूस् भाषायां कारकविभक्त्योः भेदविरहात् ड्यू टू लैक ऑफ सेपरेशन डिफरेंस अर्थस्य बाह्यरूपस्य मिश्रणं प्रवर्तते। इंटरनल मीनिंग, सेमांटिक्स एंड एक्सटर्नल एक्सप्रेशन ऑफ दिस मीनिंग, देयर इज अ मिक्सचर ऑफ दिस। यत् केस् रूपेण विश्लिष्यते रूस् भाषायाः भाषाविज्ञानस्य परम्परायां प्रायः इति प्रमुखं कारणं वर्तते, येन रूस् भाषायां किं नाम केस् इत्यपि निश्चितं वक्तुं न शक्यते, अर्थात् किञ्चित् लक्षणं नास्ति यत् सर्वैः अङ्गीक्रियते। विभक्ति स्वरूपे एक सामान्य दृष्टिः नास्ति, यद्यपि विभक्ति विषये बहव्याः कल्पनाः विद्यन्ते, अपि च अनेके ग्रन्थाः लिखिताः येषु भिन्नदृष्ट्या विभक्ति प्रभेदः केस् कैटेगरी इत्युक्ते चर्चिताः। अस्मिन् क्षेत्रे केचन विचाराः परस्परमपि विरुद्धाः सन्ति। रूस् भाषायां कारकविभक्त्योः विभागस्य प्रयत्नः करिष्यति चेत्
प्रायः इयं समस्या दूरीकरिष्यते इति मम मतम्. If a line between in a deep case and its external expression could be drawn, this problem could be probably solved. विभक्तेः आदौ विभक्त्यार्थि केस् आङ्ग्लभाषायां केस् इत्युच्यते, रूस् भाषायां शब्दः भवति पद्यश्. अर्थात् विभक्तेः सामान्यस्वरूपं स्पष्टार्थम् इत्थं वक्तुं शक्यते. विभक्तिप्रभेदेन शब्दरूपस्य परिवर्तनं भवति रूस् भाषायां. तेन प्रभेदेन एकस्मिन् वाक्ये शब्दानां समूहे वा अस्य नाम्नाः अपि च अन्येषां शब्दानां पदानां सम्बन्धः ज्ञायते. सः विभक्तिप्रभेदः शब्दस्यन्तिमभागेन वर्ड एंडिंग्स फ्लेक्शन्स संस्कृतव्याकरणस्य सुप्रत्ययसाम्यम् आवहन्ति. अर्थात् शब्दस्यन्तिमभागेन विभक्तिप्रभेदः विज्ञायते. यद्यपि रूस् भाषायाः पदेश इत्यस्य कारकविभक्त्योः वैशिष्ट्यानि सन्ति यथा पूर्वमेव उक्तं, तथापि अत्र अग्रे केस् पदेश शब्दः इत्यार्थ विभक्तिः इति शब्दः वक्ष्यते. सरलार्थम् रूस् भाषायां कति विभक्तयाः अपि च तासां के अर्थाः इत्यत्र स्पष्टतापि नास्ति, यतोहि प्रतिविभक्ति भिन्नाः अर्थाः भवन्ति, येषां कदाचित् समटाइम्स् सम्बन्धः न दृश्यते. तस्मात् कारणात् रूस् भाषायां भिन्नेषु mateषु विभक्तीनां भिन्ना संख्या दीयते. अस्मिन् विषये रूस् भाषायाम् अद्यावधि विवादाः प्रचलन्ति. आचार्यः ऐ सबलेव्स्की उवाच कदाचित् कति विभक्तयाः. अस्य प्रश्नस्य उत्तरं न केवलं कठिनम् अपि च प्रायः असम्भवमेव विद्यते. तथापि आधुनिक रूस् भाषायाः परम्परानुसारेण विभक्तयः षट् स्वीक्रियन्ते. अर्थात् इयं संख्या सर्वेषु सामान्य पाठ्यपुस्तकेषु दीयते. ताः विभक्तयाः एव सन्ति. प्रथमा विभक्तिः इति तु रूस् विभक्तीनां क्रमः. प्रथमा विभक्तिः इमिनि चिल्नि इत्युच्यते. द्वितीया विभक्तिः रजि चिल्नि इत्युच्यते. तृतीया विभक्तिः दा चिल्नि इत्युच्यते. चतुर्थी विभक्तिः पंचमी विभक्ति त्वरि चिल्नि इत्युच्यते. अपि च षष्ठी विभक्तिः प्रिद्लोज्नि इत्युच्यते. अत्रापि स्मर्तव्यं यत् कासाञ्चित् विभक्तीनां तादृशाः अर्थाः सन्ति ये विशिष्टरूपेण प्रदर्शिताः. अर्थात् तेषाम् अर्थानां प्रदर्शनाय अतिरिक्ताः अन्तिमभागाः वर्ड एंडिंग्स सेपरेट वर्ड एंडिंग्स विद्यन्ते. परन्तु इमे अतिरिक्त अन्तिमभागाः एतेषु अर्थेषु सर्वेषां शब्दानां न दृश्यन्ते. अपि च वारं वारं वेरी ऑफन तेषां स्थानं सामान्याः अन्तिमभागाः अपि प्रयोक्तुम् अर्हन्ति. अतः तादृशार्थेभ्यः विशिष्टविभक्तयः पृथक् न क्रियन्ति प्रसिद्धपरम्परायाः अनुसारेण. तथापि केचन विद्वांसः अभिप्रायन्ति यत् न तु षट् विभक्तयः अष्टविभक्तयः सन्ति, यतोहि भिन्न भिन्न अर्थाः तत्र उपभेदाः भवितुम् अर्हन्ति. रूस् विभक्तीनां नामानि सामान्यतः लेटिन् भाषायाः विभक्तीनां नामानि साक्षात् अनूदितानि भवन्ति. रूस् भाषायां वाक्ये शब्दस्य का विभक्तिः अस्ति इति तु सामान्यरूपेण प्रश्नमध्यमेन ज्ञातुं शक्यते. प्रथमा विभक्तिः इमिनि चिल्नि लेटिन् भाषायां नोमिनेटिव्स् नॉमिनेटिव इन इंग्लिश. इमां विभक्तिं संस्कृत व्याकरणे सामान्यरूपेण प्रथमा विभक्तित्वेन व्यवहर्तुं शक्यते. यत्र कः का किम् इत्यादयः प्रश्नस्य उत्तरं प्राप्यते तत्र इमिनि चिल्नि इति वक्तव्यं. यथा रामः गच्छति, कः गच्छति, रामः, अतः तत्र रामशब्दस्य इमिनि चिल्नि भवति. रूस् भाषायां रामः गच्छति, राम इद्योत् इति वाक्यं स्यात्. द्वितीया विभक्तिः रजि चिल्नि लेटिन् भाषायां जेनेटिवुस् गेनेटिवुस्. इमां विभक्तिं संस्कृत व्याकरणे सामान्यरूपेण षष्ठी विभक्तित्वेन व्यवहर्तुं शक्यते, यतोहि अत्र सम्बन्धाः प्रदर्शिताः. यत्र कस्य कस्याः इत्यादयः प्रश्नस्य उत्तरं प्राप्यते तत्र रजि चिल्नि इति गन्तव्यं. यथा सिन् दशरथी संस्कृते दशरथस्य पुत्रः. कस्य पुत्रः? दशरथस्य. अतः अत्र दशरथ शब्दस्य रजि चिल्नि भवति. अग्रे द चिल्नि इति तु तृतीया विभक्तिः रूस् भाषायां. लेटिन् भाषायां दटिवुस् डेटिव् आङ्ग्लभाषायाम्. इमां विभक्तिं संस्कृत व्याकरणे सामान्यरूपेण चतुर्थी विभक्तित्वेन व्यवहर्तुं शक्यते, या सम्प्रदानार्थे प्रयुज्यते. यत्र कस्मै कस्यै इत्यादयः प्रश्नस्य उत्तरं प्राप्यते तत्र दा चिल्नि इति अवगन्तव्यं. यथा दैत्य रामे रामाय ददातु, कस्मै ददातु, रामाय, अतः अत्र राम शब्दस्य दा चिल्नि भवति. पंचमी विभक्तिः विनि चिल्नि लेटिन् भाषायाम् अकुसटिवुस्. इमां विभक्तिं संस्कृत व्याकरणे सामान्यरूपेण द्वितीया विभक्तिः व्यवहर्तुं शक्यते. यत्र कां कां किम् इत्यादयः प्रश्नस्य उत्तरं प्राप्यते तत्र विनि चिल्नि इति अवगन्तव्यं. यथा या विजुरामो अर्थात् अहं रामं पश्यामि, कं पश्यामि, अतः रामम्, अतः अत्र रामशब्दस्य विनि चिल्नि भवति. त्वरि चिल्नि पंचमी विभक्तिः लेटिन् भाषायाम् इन्स्ट्रुमेण्टालिस् इन्स्ट्रुमेण्टल् आङ्ग्लभाषायाम्. इमां विभक्तिं संस्कृत व्याकरणे सामान्यरूपेण तृतीया विभक्तिः व्यवहर्तुं शक्यते.
पाणिनीय व्याकरणे तृतीया विभक्तिः कर्तरार्थिकरणार्थी च प्रवर्तते। रूस् भाषायामपि इयं विभक्तिः सामान्यरूपेण साधनार्थिकरणार्थी प्रयुज्यते। इयं विभक्तिरपि प्रश्नमाध्यमेन ज्ञायते, यत्र केन कया इत्यादयः प्रश्नस्य उत्तरं प्राप्यते तत्र त्वरिचिल्नि इति विभक्तिः। यथा याप्यश्रुरूचकै अर्थात अहम लेखन्या लिखामि, कया लिखामि, लेखन्या, अतः अत्र लेखनी शब्दस्य त्वरिचिल्नि भवति। अंतिमा विभक्तिः रूस् भाषायां प्रिद्लोज्नि, लैटिन् भाषायां लोकटिवुस्। इयं विभक्तिः सामान्य रूपेण अधिकारणार्थी प्रयुज्यते, अतः तां विभक्तिं संस्कृतव्याकरणे सप्तमी व्यवहर्तुं शक्यते। यत्र कुत्र कस्मिन् कस्याम् इत्यादयः प्रश्नस्य उत्तरं विद्यते तत्र प्रिद्लोज्नि भवति। यथा रामवदोमि, रामः गृहे अस्ति, कुत्र अस्ति गृहे, अतः अत्र गृहशब्दस्य प्रिद्लोज्नि भवति। एष विभक्तिः प्रयुज्यतेऽपि यदा कस्मिन् विषये आङ्ग्लभाषायां अबाउट् वॉट प्रश्नस्य उत्तरं दातव्यं, रामेऽपि ओ रामे। इयं विभक्तिः सर्वदा उपसर्गेण सह प्रयुज्यते, यत्र उपसर्गः शब्दात् प्राक् भवति, यथा आङ्ग्ले एट्, ओन्, वित् इत्यादयः। एष विभक्तिः प्राचीन रूस् भाषायां क्रियायाः आधारार्थी प्रयुक्ता आसीत्, तस्याः नाम म्यस्नि, स्थानस्य बभूव। 18 शताब्दतः म्यस्नि इत्यस्य स्थाने प्रिद्लोज्नि इति नाम्ना व्यवह्रियते। सामान्य रूपेण रूस् संस्कृत आंग्ल भाषासु विभक्तीनां तुलनात्मक सारणी एवं भवितुमर्हति। आंग्ल भाषायाः विभक्तीनां नामानि लैटिन् भाषायाम् इव भवन्ति, यथा नोमिनेटिव्स् लैटिन् भाषायां नोमिनेटिव्, आंग्ले कृपया पश्यतु। अर्थात प्रथमा विभक्ति संस्कृते, रूस् भाषायाम् इमिनिटिल् निपद्यश्, तत्रापि प्रथमा, परन्तु रूस् भाषायां क्रमः किञ्चित् भिन्नः अस्ति। पश्यतु, प्रथमा द्वितीय चतुर्थी तृतीय पञ्चमी, अत्रापि आङ्ग्लभाषायाः नामानि दत्तानि। यथा भवन्तः पश्यन्ति, रूस् भाषायां तु 6 विभक्तयः न तु 7, अर्थात् पंचमी विभक्तिः संस्कृते अस्ति। आङ्ग्लभाषायाम् एब्लेटिव् इति कथ्यते, रूस् भाषायां नास्ति, तस्मिन् अर्थे रजिजिल्नि प्रयुज्यते। रजिजिल्नि यथा सामान्यरूपेण षष्ठ्याः विभक्तेः एनलग् भवति, तत्र एक एव विभक्तिः इत्येव, इति तु विशिष्टः भेदः अस्ति उभयोः विभक्तिपद्धत्योः। अत्र साक्षात् इदानीम् अस्मिन् विषये किञ्चित् वक्ष्यामि। अत्र साक्षात् एकस्मिन् विशिष्टे अन्तरे वक्तव्यं यत् द्वयोः भाषयोः वर्तते। आधुनिकरूसे संस्कृतस्य पंचमी विभक्त्याः एनलग् नास्ति एव, अतः पादानस्य भिन्नार्थेषु रजिचिल्नि जेनेटिव् आङ्ग्लभाषायाम् एव उपयुज्यते, उपसर्गेण सह विना च। अत्र एकया विभक्त्या एब्लेटिव् जेनेटिव् च संस्कृतस्य पंचमी षष्ठी च इत्यनयोः अर्थाः प्रकाशिताः। अर्थात यत्र कस्मात् कुतः इत्यादयः प्रश्नस्य उत्तरं प्राप्यते तत्र रूस् भाषायां रजिचिल्नि इति गन्तव्यम्। उदाहरणानि अपि सन्ति, परन्तु समयः अपि न्यूनः अस्ति, अतः सर्वं न वक्ष्यामि, संक्षेपेणैव वक्ष्यामि इदानीं। विभक्ति परिवर्तनं विशेष्यानां विशेषणानां च सर्वनामानां संख्यावाचकानां च प्रचलति, परन्तु अस्यां चर्चायां केवलं विशेष्यानां नाउन्स् विभक्ति परिवर्तने विचारणं वर्तते। रूस् भाषायां विशेष्यानां विभक्ति परिवर्तनं स्क्लन्येन्य सुषिस्त्वितिल्निः कथ्यते, आङ्ग्लभाषायां नाउन् डिक्लेन्शन्। एतदपि स्मर्तव्यं यत् रूस् भाषायां शब्दस्य अन्तिमा भागाः अकञ्चान्य वर्ड् एण्डिङ्ग्स् संस्कृतव्याकरणस्य सुप्रत्ययसाम्यम् आवहन्ति। इदं विभक्ति परिवर्तनं त्रिविधं भवति, अर्थात् सामान्यरूपेण तस्य परिवर्तनस्य 3 भेदाः सन्ति। देयर आर 3 टाइप्स ऑफ डिक्लेन्शन, यैः शब्दानाम् अधिकतमः भागः परिवर्तते। मोस्ट ऑफ द नाउन्स चेंज अकॉर्डिंग टू वन ऑफ दीस् 3 टाइप्स, परन्तु अपवादाः अपि भवितुमर्हन्ति। प्रतिभेदं शब्दानां भिन्नाः अन्तिमा भागाः योजनीयाः विभक्ति परिवर्तनाय। प्रतिभेदम् अन्तिमा भागानां भिन्नः समूहः विद्यते। अर्थात आंग्ल भाषायाम् अपि किञ्चित् वक्ष्यामि। Words which belong to the same type of declension, there are 3 types of declension, will have the same word endings in the same cases. समानासु विभक्तिषु समानाः एव अन्तिमा भागाः भवेयुः। 3 भेदेषु शब्दस्य कः भेदः भवति तदर्थं लिङ्गं ज्ञातव्यम्, अपि च प्रथमा विभक्त्याः एकवचनस्य रूपस्य अन्तिमभागः ज्ञातव्याः। तोपि एक तुलनात्मक सारणी भवति, कृपया पश्यतु। अत्र तु विभक्तयाः सन्ति, केसेस् रूस् भाषायां विभक्तयाः सन्ति। अत्र तु डीप केसेस् अर्थात् सिमेंटिक रोस् ये रूस् भाषायां भवितुमर्हन्ति, कारकानि वा तथैव यदि भवितुमर्हन्ति तथैव पृथक् कर्तुं शक्यन्ते। प्रायः द्रष्टुं प्रायः शक्यते कियत् साम्यम् उभयोः भाषयोः विद्यते।
भेदः अपि किञ्चित् अस्ति, परन्तु साम्यम् अस्ति। निष्कर्षः इति तु तथैव भविष्यति। निष्कर्षरूपेण विवक्षामि यत् पाणिनीयस्य कारकविभक्तिसिद्धान्तः सर्वासां भाषाणां विभक्तिपद्धतीनां केस् सिस्टम् निर्धारणाय प्रयोक्तुं शक्यते, यासु विभक्तयः एव भवन्ति। अर्थात् यत्र विभक्तिरूपपरिवर्तनं प्रवर्तते, मुख्यशब्दस्य रूपपरिवर्तनं प्रवर्तते भिन्नासु विभक्तिषु, यत्र भिन्नभिन्नार्थाः सन्ति। रूस् भाषायां प्रायः पाणिनेः सूत्राणि वा नियमाः, न तु सूत्राणि, यतोहि सूत्ररूपेण प्रायः तादृशाः विद्वांसः आधुनिककाले न सन्ति, परन्तु तादृशाः नियमाः अपि कर्तुं शक्यन्ते, यतोहि उभयोः भाषयोः सामान्याः विभक्तयः समानार्थेषु प्रयुक्ताः बहुवारं, वेरी ऑफन, अर्थात् प्रयोगदृष्ट्या अधिकं साम्यं दृश्यते। धन्यवादः इत्युक्त्वा विरमामि।